देवाय जगन्नाय जनमक्कवर्धिने जगत्तकेशाय जनमत्तवक्त्राय जनधन्वने जनमो गिरिजाय जगविष्टाय जनमो चेतुमते जनमो ह्रस्वाय जमामनाय जनमो बृहते जवर्जीयते जनमो वृद्धाय च संवृत्मने जनमो भद्रियाय च प्रथमाय जनमो धीराय जनमज्जीव्याय द्वितीयाय जनमो ऊर्ध्वाय च वत्स्वन्याय जनमस्त्रोदस्याय च द्वीर्याय च नमो ज्येष्ठाय जगरिष्ठाय जनमः पूर्वजाय च पठजाय जनमो मध्यमाय च पकल्पाय जनमो जगद्याय च बुद्ध्याय जनमः सौख्याय च प्रतिजज्ञाय च नभो जयव्याय च नमः उर्वज्ञाय च कल्याय च नमः श्लोक्याय च वसान्याय च नभो वन्याय च लक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः साधुरताय च नभस्तूराय च पविन्दते च नमो वर्मिणे च वरोधिने च नमो वल्मिने च कवदिने च नमः श्रुताय च श्रुतशयनाय च नमो दन्तव्याय च हनव्याय च नमो नित्यमे च प्रमृजाय च नमो गौताय च प्रहिताय च नमो एत्ने च वैजायुधिने च नमः स्वादिभाय च सुगन्धने च नमः श्रुत्याय च भक्त्याय च नमः काट्याय च नीत्याय च नमः सोम्याय च सरस्याय च नमो वैदन्ताय च नमः कोप्याय च वट्याय च नमो वट्याय च वट्याय च नमो मेह्याय च विद्युत्याय च विद्युत्याय च तप्याय च नमो वास्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः सहोत्राय च रुणाय च नमः चक्राय च मधुमतये च नमः अग्रे वधाय च दूरे वधाय च नमो अन्ध्रे च कनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः नाराय नमः चमयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः दैत्याय च गौल्याय च नमः भाग्याय च भाग्याय च नमः प्रतरणाय नमः ताट्याय च लाभ्याय च नमः दक्ष्याय च मेढ्याय च नमस्तिगत्याय च प्रभाग्याय च नमः हिरण्याय च प्रहत्याय च नमः किगुञ्जलाय च चयनाय च नमः प्रवर्धिने च बुलन्दये च नमः गृह्याय च वत्सल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो अक्रदय्याय च निवेद्याय च नमः पागंतव्याय च रजस्याय च नमः चुट्याय च हरित्याय च नमो लप्याय च नमो ऊर्ण्याय च सौवर्ण्याय च नमः पाण्याय च वर्णसत्याय च नमो गुरुमाणाय च विघ्नदये च नमः आख्यतवे च प्रख्यतवे च नमो भक्तिर्येभ्यो देवानागमृतेभ्यो नमो विक्षीणकेभ्यो नमः निर्गतेभ्यो नमः वीवत्येभ्यः द्रवेदन्दसत्वते दरिद्रं लीलोहिता एषां वरुणानाम् एषां पशूनां माभैर्मा रामो नृताङ्कित्यनामवत् यादैरुद्रशिवो तनो शिवा विश्वावेषति शिवो रुद्रस्य वेषति देयानो मृडजीवसे इमाकं रुद्राय तपसे प्रवर्तिने क्षयत्नीराय प्रवरामे मते त्रिपदे चतुष्पदे विश्वं पुट्टं ग्रामे अस्मिन्ननातरं नृणानो रुद्रोतनो मयस्यते क्षयत्नीराय नमसामते मते चतुश्चयोश्च मुनिराय जयपिनादस्यामतवरुद्रप्रणीतौ मानो महान्तमुदमानो अर्भगं मानपुत्रं तमुदमान उत्थितं मानो दीपितरं बोधमादनं प्रियामानत्तर्वो रुद्रवीर्या मानस्तोके तनये मानमायुषमानो कौषमानो अच्चेन्दुवीर्यः दीनान्मानो रुद्रवामिदो मदेन विष्णन्तो नमसा विनयमते आरात्ते गोगणपतपूरुषग्ने क्षयत्वीराय सुम्नभस्मेते अस्तु अतिजदेव प्रोक्यता च नक्षर्म यच्चद्विविरः सुहिश्रितं कर्तसदं युवानं प्रगण्णभीममुपात्तमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्युपबन्धुसेना हरिणो रुद्रस्य हेतर्वणक्तवरिद्वैषच्चतुर्पतिरगायोः अपस्थिरो भगवद्दत्तनुष्ममीक्षस्तोकाय तनयाय प्रणय परमे दृष्टाय जन्निजाय कृत्यं वदानाजन विनाकं विप्रदागहि विकृतविलोकित नमस्ते अस्तुवाः नमस्ते सहस्रकं नैतयोन्यमस्मन्यपवन्दुताः सहस्राणि सहस्रदा बाहोस्तव हेतयः तव स्वामीजानो भगवः पराचीनामुदाकृति सहस्राणि सहस्रजो जय रुद्रादिभूम्या तेनागं सहस्रयोजने वदन्वानि जन्मसि सत्यर्णवेन्दरिक्षे महादि नीलग्रीवाचनिकण्ठा सर्वादहक्रमाजराः नीलग्रीवाचनिकण्ठादिवं रुद्रापश्रिताः हे वृक्षेषु सत्विञ्जना नीलग्रीवाविलोहिताः हे भूतानामधिपतयो विशिखासक्तवर्तिनः ये अन्येषु विद्यन्ते पात्रेषु व्रतोदनान्
ये पदावतिरक्षयायुलप्रदायभ्युत ये तीर्थानि प्रचरन्ति श्रीरावन्तो निशङ्किनः य एतावन्तश्च भूयागं सस्तदिशो रुद्रावृतस्थिरे तेनागं सहस्रयोजने वधन्वानि जन्मसि नमो रुद्रेभ्यो जय पृथिव्यां येऽन्तरिक्षे जय दिव्ये रावन्नम्बोधो वर्षमिषमत् द्योदश प्राचेर्दश दक्षिणादश प्रदेशेर्दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्ते नो हृदयन्तु तेजम् यच्च भवद्वेष्टितं भोजं मे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बद्धरो नमस्योर्मुष्टिजमावृतात् सच्च मे भजच्च मे प्रियञ्च मे नुभावच्च मे कामच्च मे सौमनसश्च मे वद्यञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे पुगश्च मे द्रविणञ्च मे यन्था च मे दत्ता च मे क्षेमश्च मे धृतिश्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे क्षीरञ्च मे लयश्च वरदञ्च मे मृतञ्च मे चक्रञ्च मे नामयश्च मे जीवातश्च मे युक्तञ्च मे नमित्रञ्च मे भयञ्च मे शिवञ्च मे क्षयञ्च मे सूता च मे धुनञ्च मे ॐ शान्ति शान्ति शान्तिः वेलाय महादेवमग्रापयामि वदक्तवदाय महादेवं दर्शय देवदेवान्तरमाथमनियं कामे भवद्भवस्वः सर्वभूतनाय नमः हरिब्रह्मानैवेद्यं निवेदयामि उदाविदानमसि आत्मनीयं समर्पयामि समस्तोपचारान् समर्पयामि ॐ कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वानजोः परेण न कन्दीतं गुहायां विप्रजने तर्त्यजयो विशन्ति सर्वाभ्यो देवताभ्यो नमः कर्पूरं दर्शयामि आत्मनीयं समर्पयामि रक्षां धारयामि ॐ हर अनेन भुजावधानेन भगवान् सर्वात्मक श्री रुद्रस्य प्रभुसनो वर्धो भवतो रुद्र संरक्षतो ददास्तु ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रवन्द्यवतो ऋषभे नमः नमस्ते अस्तुतन्वने बाहुव्यामुदते नमः आदयिषुस्थिवतमाशिवं बहूवते तनुः शिवाय रत्यायातमतयानो रुद्रमुडय याते रुद्रशिवस्तनुरघोराभावकाशिनी जयादस्तनुवासन्तमय गिरिशन्ताब्जाभिः यामृं गिरिशन्तहस्तेऽपि वर्षस्रवे शिवाङ्गरित्रतां गुरुमायिनं ते पुरुषं शिवेन मनसा पापिशाचावदामि प्रधानं सर्वमिच्छेदशोधमुदमनाथद अद्यवसति वक्ताप्रमोदैव्याभ्यय अयेन सर्वान् सर्वाचयादधार्य असंवृत्तां ब्रह्मणवतमकृष्णमङ्गलः ये च मागमवता विदोदिष्टस्सा सरस्वशोभैषाग्मेडीम् असौर्यो सर्पतिहीरग्रीवो विलोहितः तेनं भोगादिशन्नदिशन्नमहार्यः तदैनं विश्वा भूतानि तदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुते अतो ये अस्य सत्त्वानो वन्देभ्यो करन्नमः प्रमञ्चतन्वनत्वमवयोरात्मयोर्ज्यां यास्तते अस्नगिरवः परातापगो भव अवतप्यतमस्वं सहस्राक्षजते जुले ऋषीर्यतुल्यानां मुखाशिवो न सुवना भव विद्यन्तरक्कवर्तिनो विशल्यो माणवागमुदा अनेशन्नच्छेदमहाभुरस्तिन जङ्गले याते कर्मे दुष्टमशक्ते बभूवते तनुः विनास्मान् विश्वतत्त्वमयक्ष्मया परिव्रजा नमस्ते त्वायुधायानाददाय विष्णवे वाद्यामुदे नमो बाहुभ्यां तवसन्मने हरिते तन्मनो हेतरस्मान् पुनः कृतवादे अस्मिन् नमो हिरण्यवागवेसेनवन्दे दिशां जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सत्पिञ्जराय त्वशीमते पदीनां पतये उग्रजोगिव्याधिनेन्नानां पतये नमो नमो हरिकेशाय मवीदिने पुष्टानां पतये नमो नमो दिशतां पतये नमो नमो रुद्राय तभाविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय पतये वृक्षाणां पतये मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय नदीनां पतये नमो नमो उच्चये गोजाय ीनां पतये नमो नमः कृष्णवीताय तावते तत्त्वनां पतये नमः सामानायिनीं व्याधिनीनां पतये नमो नमः कुपायनिरङ्गिणे स्थैराणां पतये नमो नमो इषुतिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्नायूनां पतये नमो नमो
परिचरोजोरण्यानां पतये नमो नमस्त्रकाविभ्योजिकागं सद्योमुष्णतां पतये नमो नमो नक्खञ्जरभ्यप्रकृतानां पतये नमो नमः उष्णीजिने हरिजराजकुलञ्चानां पतये नमो नमः ऋषुमभ्यो नन्भाविभ्यश्च नमः तन्भवनेभ्यप्रतिततामेभ्यश्च भो नमः यच्छद्यो विदर्शद्भ्यश्च भो नमो अद्यभ्यो विद्यद्भ्यश्च भो नमः यच्च भो नमः तद्भ्यश्च भो नमः तद्भ्यो धामभ्यश्च भो नमः सभाभ्यश्च भो नमो अश्वेभ्यो त्वदिभ्यश्च भो नमः व्याधिनीभ्यो विविद्यन्तेभ्यश्च भो नमः गुणोभ्यत्रकं कलीभ्यश्च कृत्सेभ्यो कृत्सवदिभ्यश्च भो नमो व्रातेभ्यो व्रातपदिभ्यश्च भो नमो गणेभ्यो गणपतिभ्यश्च भो नमो विरूपेभ्यो विश्वरूपेभ्यश्च भो नमो अक्षुल्लकेभ्यश्च भो नमो रथिभ्यो रथेभ्यश्च भो नमो रथेभ्यो सेनाभ्यश्च भो नमः क्षत्रुभ्यस्सङ्ग्रहीतृभ्यश्च भो नमः तक्षभ्यो रथकारेभ्यश्च भो नमः कुलालेभ्यश्च भो नमः पुञ्जष्टेभ्यो निजानेभ्यश्च भो नमः ऋषुकृभ्यो धन्वकृभ्यश्च भो नमो शनिभ्यश्च भो नमः क्षभ्यश्चपदिभ्यश्च भो नमः नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च दिगन्धाय च नमः कवर्धिने च कृत्तकेशाय च नमः सहस्राक्षाय च जलतन्वने च नमो गिरिजाय च विविष्टाय च नमो तेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहदे च वर्षीयसे च नमो वृद्धाय च संवृत्मने च नमो अग्र्याय च प्रथमाय च नमः जिगाय च नमः शीघ्र्याय च सेव्याय च नमः और्व्याय च वत्सल्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो दुग्नियाय च नमः सौम्याय च प्रतिसद्याय च नमो याम्याय च क्षेम्याय च नमः उर्वण्याय च गल्याय च नमः श्लोक्याय च वसान्याय च नमो दुक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आसुजैनाय च आसुरदाय च नमः चोराय च विन्दते च नमो वर्मिणे च वरूचिने नमस्कृताय च श्रुतसेनाय च नमो दन्दप्याय च खनज्ञाय च नमो कृष्णवे च प्रभृजाय च नमो दूताय च प्रहिताय च नमो निशङ्किने च श्रुतिमते च नमः युधिने च नमः स्वायुधाय च सुधन्वने त्रमश्रुत्याय च वत्याय च नमः काट्याय च नीप्याय च नमः सोत्याय च सरस्याय च नमो नाद्याय च वैसन्ताय च नमः कोप्याय च नमो वट्याय च नमो वेद्याय च विद्युत्याय च नमः ईन्द्रियाय च तप्याय च नमो मात्याय च रेष्म्याय च नमो मास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः चन्द्राय च वजुपते च नमः धीमाय च नमो अग्रेवधाय च दूरेवधाय च नमो अन्द्रे जहनीयसे च नमो मृत्येभ्यो हरिवे च यो नमस्काराय नमः चम्भवे च मयोभवे च नमः चङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः श्रेत्याय च गूल्याय च नमः प्रदर्णाय च होत्तरणाय च नमः धान्याय च लाद्याय च नमः तप्याय च भैण्याय च नमस्तिगत्याय च प्रभात्याय च नमः हिरण्याय च प्रपत्याय च नमः किगंजिलाय च क्षयनाय च नमः कवर्धिने च बुलन्ते च नमो धृत्याय च नमः कल्प्याय च हेत्याय च नमः काट्याय च गह्वरेष्ठाय च नमो कृतज्ञाय च भेट्याय च नमः पागुन्दप्याय च रजस्याय च नमः अदित्याय च नमोलोप्याय च लप्याय च नमः ऊर्व्याय च सौर्व्याय च नमः कर्ण्याय च वर्णसत्याय च नमो मधुरमाणाय च विघ्नते च प्रक्षितवे च नमो वक्तिकेभ्यो देवानमृतयेभ्यो नमो विक्षीणकेभ्यो नमो विजिन्वत्केभ्यो नमः निर्गमेभ्यो नमः मीवत्केभ्यः ग्रामे अन्धसर्पते परिगणनीललोहिता येषां पुरुषाणाम् येषां पशूनां मामेर्मा रोमो येषां किञ्चनामपद यादे रुद्रशिवा तनो शिवा विश्वाह भेषजी शिवो रुद्रस्य भेषजी तयानो मृडजीवसे हिमागं रुद्राय तपसे कवर्मिने क्षयद्वीराय प्रवरामे मते चतुष्पथे विश्वं वट्टं ग्रामे अस्मिन्ननादरं ईडानो रुद्रोतनो मयस्कदिक्षयद्वीराय नमसा विधेवते यच्छञ्जयोस्तमनुगायते पिनादनस्यामदवरुद्रप्रणीतौ मानो महोन्तबुधमानो अर्भगं मानौ
स्कन्दमुलमान उच्चितम् आनोवरी पितरपोदमातरं प्रियामानस्तरुवो रुद्रवीर्षः मानसोकेतनये मान आयुषमानो गोषमानो अश्वेतुरीरिणः नीरान्मानो रुद्रभामितोपदेन विष्मन्तो नमसा विधेमते आरात्ते घोग्नमुदपूरुषग्ने क्षयद्वीराय सन्नमस्मे ते अस्तु रक्षाचनो अधिविदेव प्रोक्तनाचनश्चर्मयत्यद्विवरः दुहिष्यसङ्गर्तसनयुवानं मृगन्नभीममुपात्तमुग्रं वृषाचरित्रे रुद्रस्तवाडो अन्यन्ते अस्मन्यव बन्धुशेलाः परिणो रुद्रस्य हेतर्मनक्तवरिद्वेषस्य दुर्मतिरगाजोः सहस्रकं हेतयोन्यमस्तुन्यपुमन्धुताः सहस्राणि सहस्रदा बाहवोस्तव हेतयः तासावीचानो भगवत्पराचीनामुखाकृति सहस्राणि सहस्रजोजे रुद्रादिभूम्याः तेषाकं सहस्रयोजने वदन्वाणि जन्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भवामि नीलग्रीवाचनिकण्ठाचर्वाचर्वाचराः नीलग्रीवाचनिकण्ठाभिमुखं रुद्रावसृताः सर्पिञ्जरो नीलग्रीवा विलोकिताः ये भूतो नामदिवतयो विचिकासक्तवर्तिनः ये अन्येषु विविद्यन्ते वात्रेषु भूतो जनान् ये मधामधिरक्षयैलभृदायभ्यः ये ते अत्राणि प्रचरन्ति सुखावन्तो निषङ्गिरः एतावन्तश्च भूयागं दृश्यो रुद्राभिदत्तिरे तेषागं सहस्रयोजने बुधन्वाणि जन्मसि नमो रुद्रेभ्यो जय पृथिव्यां जयेऽन्तरिक्षे जय दिव्येषामन्भवतो तेभ्यो दशप्राचेर्दश दक्षिणो दश प्रचीचेर्दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्ते दोमडयन्तु तेजं विष्णोन् जयतिदं भोजं भेदसामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं गुरुवारकमिव बन्धरोर्मृत्योर्मुक्तिजमामृतात् ओच्च मे सोमकाच मे पयच्च मे नसच्च मे विदञ्च मे मृदुच मे शक्तिश्च मे सपीतिश्च मे कृषिश्च मे वृत्तिश्च मे जयत्रं च महोत्पद्यञ्च मे राजच्च मे भक्तञ्च मे पुर्तिश्च मे विभुज मे प्रभुज मे बहुज मे भूजच्च मे पूर्णञ्च मे पूर्णतरञ्च मे कृतिश्च मे च मे नञ्च मे क्षुच्च मे व्रीहजच्च मे यवाच्च मे माचाच्च मे तिलाच्च मे मुद्गाच्च हल्वाच्च मे गोधूमाच्च मे मधुराच्च मे प्रियङ्कवच्च मे नवच्चामाकाच्च मे धीवाराच्च मे ॐ शान्ति शान्ति शान्तिः अभिषेकोऽस्तु बलाय नमः धूपमग्रापयामि बलप्रमुदाय नमः देवं दर्शयामि धूपदीपान्तरमातमनीयः स्वामी भवद्भवस्वा सर्वभूतगुणाय नमः कलिवरं महादेवेत्यं निवेदयामि अमृतादानं श्रीनाथमन्यन्नोक्यामि भवद्भवस्वः मनोन्मनाय नमः कर्पूरताम्बूलं निवेदयामि समस्तोपचारान् समर्पयामि वेदान्तविज्ञानसुनिश्चितार्थ सन्न्यासयोगाद्यतयः शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ति सर्वे सर्वापदेवताभ्योर्वाकल्पनां दर्शयामि आत्मनीयं दास्यामि रक्षां धारयामि ॐ हरा ॐ ह्रानेन भुजं भगवान् सर्वात्मका श्री शंकर सुप्रसन्नोर्धो भवतो शंकर संरक्षतो ददः नमोते रुद्राय ओ नमस्ते रुद्रमन्योतो देवे नमः नमस्ते तन्मने मारुभ्यां नमः याते च्युतमाजुम्बोधे शिवासनोदुमरे नाते दरिवातनोदुराशिनी तयानतनुवासन्तमयाकृतं जाविषये आमृतमुदन्तहस्तैव सत्त्वे शिवांग तथांग मायगं देवपुरुषं वेद श्रेणोदात्वादिशाचावनामि तथा नस्तवमिच्यते शुभं धुमनस् नद्यवोदयवक्तापदमोदयो अयगच्छ सर्वान् ब्रह्मयन् सर्वाच्चयाद्धान्यः अवयस्तामयोन्यते नृसिंहकलः एचेमासं रुद्रायणोदयस्लासकस्सोवैखाकुण्येतीमे श्रीभोविलोकितः उदयनं गोपादशन्नशन्नदार्यः उदयनं विश्वामूतानसृष्टमणयातनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय विविधे अतो ये श्रत्वाणोऽहं देव्यो नमः प्रवञ्चनन्नस्तवयो राज्ञोऽद्य
राष्ट्रे अत्रो अपराधा भगोपा अवदत्त जनसुखम दासा कृते श्री कल्याणम जन्नक वर्तिनाम सल्यबाणवाहं मुता अनेसन्नश्रेष्ठ महापुरुष संगति यादे धर्मे दक्षमहस्ते भूपते तनो तयास्मान विश्वदक्षमस्मे आपनिभुज नमस्ते स्वायुधाय नागाय वाभ्यां मुदे नमो बाहुभ्यां नमने प्रजे जन्मनो हेतिरस्मान् मनक्तमस्तः अतो विदस्तवादे अस्मिन् जय नमो यज्ञवावेशेनान्ये शान्तपदे नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पदये नमो नमः सस्मिञ्जराय श्रीमदे पदीनां पदये नमो नमः बभ्रसाय विभ्योदनयन्नां पदये नमो नमो हरिकेशायोपवेदिने पुष्टानां पदये नमो वस्य हेद्ये जगतां पदये नमो नमो रुद्राय क्षेत्राणां पदये नमो नमः सूताय अन्त्याय नमो नमो रोगिणाय पदये वृक्षाणां पदये नमो नमः मन्दिरे कक्षाणां पदये नमो नमः भुवन्ते वार्यवसुधाय वृदीनां पदये नमो नमो उच्चैर्घोषाय गृन्दे देवत्ये पदये नमो नमः कृष्णवेदाय धावते सत्पुनः पदये नमः नमस्समानाय निर्व्याधनः यादनीनां पदये नमो भगवान् संगिने स्तेनानां पदये नमो संगिने श्रीमते दशराणां पदये नमो नमो वंशते परिवंशते स्थायूनां पदये नमो नमो चेरवे कारण्यानां पदये नमो नमः सुन्दर्व्यामुदां पदये नमो नमो सुमद्योनक्तञ्जरगण्णानां पदये नमो नमो उष्णीशने गिरिजराय कुलञ्जानां पदये नमो नमः तन्वाभिभ्यश्च वो नमो नमः तन्वानेभ्यः प्रैददानेभ्यश्च वो नमो नमः आयच्छद्योभ्यश्च वो नमो नमो अस्यद्योभ्यश्च वो नमो नमः आशीनेभ्यश्च नमस्तुभ्यो जाग्रद्भ्यश्च वो नमो नमस्तुष्टभ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यश्च भावदिभ्यश्च वो नमो नमो अश्वेभ्यो स्वदिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविधम्भ्यश्च वो नमो नमो गुणाभ्यश्च गुणमदिभ्यश्च वो नमो नमो वृक्षेभ्यो वृक्षपदिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपदिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः सुलभेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः शत्रुभ्यश्च गृहीतभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टे विषादेभ्यश्च वो नमो नमः ऋषिगद्भ्यो जन्मगृभ्यश्च वो नमो नमः स्वनेभ्यश्च वो नमो नमः स्वभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपते नीलग्रीवाय श्रीगण्डाय च नमः कवर्धिने च युक्तकेशाय सहस्राक्षाय जन्मने च नमः गिरिविष्टाय च नमः मेढुष्टमाय चेष्मदे च नमः रसवाय च वामनाय च नमः मृते च वर्षे च नमो वृताय समृद्मने च नमः क्रियाय च पदमाय च नमः आसमेधाय च शेक्रियाय च चेप्याय च नमः ज्ञाय च वत्सन्याय च नमः स्वदस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च पूर्वजाय च वर्जाय च नमो मध्यमाय च विकल्पाय च नमो च पुण्याय च बुद्ध्याय श्लोक्याय च पैसर्याय च नमो याम्याय क्षेम्याय च नमो उर्वर्याय च कल्याय श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च परिश्रवाय च महासेनाय च सुराय च मसूराय च वन्दे च नमो वर्णे च वरुत्रे च नमो बल्ये च वसे च मस्दाय सेनाय नमो दन्दभ्याय च हनन्याय च नमो दुष्णवे च प्रमजाय भूताय च कलिताय च नमो संगिने च जिमते च चिन्ने च वैश्वायुने च नमः स्वायुनाय च तन्मने कृत्याय च पत्याय च मक्काट्याय च नीप्याय च नमस्सूत्याय आद्याय च वैसन्दाय च मक्कोप्याय च वश्याय च नमो वर्ष्याय वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ऐत्रियाय च आदप्याय च वाध्याय च रेष्म्याय च नमः वास्तव्याय चवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च आत्माय संगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्ने सूरे वजाय च नमो हन्द्रे सहनीयसे च नमः वत्सेभ्यो हरिकेशे
नमस्काराय नमः संभवे च मयो भवे च नमः शंकराय च नमः शिवाय शिवधराय कीर्त्याय च कूल्याय च नमः भार्याय च वार्याय च प्रधरणाय च उत्तरणाय च नमः आधार्याय च आलाद्याय षष्ट्याय च वेण्याय च नस्योत्वाय च प्रवाह्याय नमः च प्रपत्याय च नमः कृंसराय च क्षयनाय च प्रवर्तने च पुरुषे च नमो गोप्याय च दुर्गाय च सल्प्याय च हेट्याय च नमः काट्याय च स्वरेट्याय च नमो दयाय च वेद्याय च नमः पाहुंसव्याय च शुष्क्याय च हृत्याय च मौरव्याय च सौरभ्याय च नमः ऊर्व्याय च सूर्याय च प्रज्ञाय च वनसत्याय च नमः भगवानाय च आकृतते च प्रकृतते च नमः वक्रेभ्यो देवानां हृदयेभ्यो नमः क्षीणकेभ्यो नमः शुण्डकेभ्यो नमः नरदेभ्यो नमः मीघकेभ्यः ग्रापे अन्धसस्पते दरिद्रण्यलोकित येषां पुरुषाणां मेधां मा भैर्मा रामेषां किञ्चनां मते गाते रुद्रशिवादनो शिवा विश्वाः रुद्रस्य वेषजीदयानां जीवसे मारुं रुद्राय नमसे कपद्ने कैर्वीराय प्रभरामे मतिं यदानत्संहृत्वते चतुष्पदे विश्वं वृत्तं ग्रामे अस्मिन्ननाथं प्रणानो रुद्रोधनो मयस्कृक्षैर्वीराय नमसा विदेमते यश्चञ्चयोश्चमनराय जेक्ता तदस्यां रुद्रप्रणीतौ मानामहान्तमुदमानोर्भरं मानौच्छन्दतमानं मानामदेपितरं मोदमातरं प्रियामान् तनुवो रुद्रनिर्जः मानस्तो गेतन हेमान आयुष्मानो गोषमानो वीरान्मानो रुद्रभामितावधीरविस्मन्तो नमसा विदेमते आराध्ये गोग्नोदपूरुषप्ने क्षैर्वी सुम्नमस्मेते अस्तु रक्षाजुनो दिदेव प्रोक्यदासनशर्म यच्छर्यवरः सुधिकृतं हदं विवाणं मृगण्णदेववत्नमुद्रं राजनिते रुद्रस्तवान् कन्यन्ते अस्मिन्यवन्दसेनाः परिणो रुद्रस्य हेदर्वरक्तपरिद्वेषः दुर्मर्घायोः अवत्सिरामवद्वत्सनुट्टमेत्तस्तोकाय च न्यायमृय वेदुष्टमस्वदमशिवोणस्समणाप्व परमे वृक्षायुधं दायगत्यं विजानासरविनां विप्रदा विकीर्य विलोकितनमस्ते अस्तु भगवः यास्ते सहस्रकं हेतयो निमत्कल्यवन्दताः सहस्राणि सहस्रदा भागवोस्तव हेतयः आसानीशानो भगवत्पराचीनां कान्ति सहस्राणि सहस्रसो हे रुद्रादिभूम्या तेषां सहस्रयोजने पुनन्मानिन्मसि अस्मिन् महत्यन्नवेहेऽन्तरिक्षे भवाति नीलग्रीवासतिगण्डाः सर्वादः क्षमाचराः नीलग्रीवासतिगण्डादिहं रुद्रावस्थिताः ये वृक्षेषुस्पिञ्जरा नीलग्रीवाविलोकिताः ये भूतानां मतिपृथिव्यापतिगासकवर्तिनः ये अन्येषु विद्यन्ति पात्रेषु भोजनानि ये पदाम्बुदक्षैलप्रदायुक्तः ये तीर्थानि प्रसरन्ति सुगावन्दोऽनुसंगिनः ये हेदावन्दश्च पूजावन्दसोरुद्रावन्दः तेषां सहस्रयोजने ब्रह्माणन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवेशामस्तेभ्यो दश प्राचे दश दक्षिणां दश प्रदेशे दशोदास्तेभ्यो नमस्तेनामृयन्तेयं दुष्मो यच्छन त्वेष्टिजं भोजं वेत्तदामे त्र्यम्बकं भजामहे सुगन्धिं पुष्टिवर्धनं उर्वार्गमिवन्दना मृत्योर्मुषे मामदात् अस्मात् मे मृत्तिका च मे करेश्च मे पर्वतात् मे शिरदात् वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शीशं च मे कृपश्च मे श्यामं च मे लोहञ्च मे अग्निश्च महावश्च मे वीर्यश्च मोषधयश्च मे कृतवक्षं च मे ग्राम्याश्च मे वधवारण्याश्च विद्यं च मे विद्युश्च मे बोधं च मे बोधिश्च मे वश्च मे वस्तु कर्म च मे शक्तिश्च मे अर्थश्च मे येमश्च मे दिश्च मे गतिश्च मे ओम शांति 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 बलाय नमः स्तु बलाय नमः धूमं अग्रामयामि बलप्रदाय नमः दीपं दर्शयामि लोकदेवान्तरमातुर्य समर्पयामि भोर्भुवः स्वः सर्वभूतगणाय नमः कलेवरं महानैवेद्यं निवेदयामि अमृतां से आचमनीयं प्राप्यामि भोर्भुवः स्वः मनोन्मनाय नमः कर्पूरताम्बूलं निवेदयामि समर्पयामि सकरं विभावं परमेश्वरोदनं यत्पुण्डरीकं पुरमत्य सद्वस्तं तत्राविरक्तं गगनं विशोकस्तस्मिन् यदन्तस्तद्वासिनम् अवैतवसर्वाभ्यदेवताभ्यो नमः कर्पूरं दर्शयामि आचमनीयं समर्पयामि रक्षां धारयामि ॐ हिरण्यगोत्रप्रेतं हरारेण
पूजा विधान भगवान सर्वात्मक श्री नीललोहित प्रसन्नो नीललोहित संरक्षतो दधास्तु। ओम नमो भगवते रुद्राय